అందరికీ నమస్కారం మనం కొన్నిసార్లు ఏ పని చేసినా కూడా మనకు ఆటంకాలు కలుగుతూ ఉంటాయి అలా ఆటంకాలు కలుగుతున్నప్పుడు మనము కార్యసిద్ధి హనుమాన్ మంత్రంను మనము జపించిన విన్నా లేదా మనము చదివినా కూడా మనకు మనం చేసేటువంటి కార్యం అనేది సిద్ధిస్తుంది ఇప్పుడు కార్యసిద్ధి హనుమాన్ మంత్రాన్ని విందాము త్వమస్మిన్ కార్యనిర్యోగే प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमान् यत्नमास्ताय दुःखक्षेखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमान् यत्नमास्ताय दुःखक्षयकरो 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमान् यत् नमास्ताया दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत् नमास्ताया दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत् नमास्ताय दुःखक्षयखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत् नमास्ताय दुःखक्षेखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षेखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षेखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताय दुःखक्षेखरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्ताया दुःखक्षयकरो भव